श्री गणेशाय नमः। श्री घटिकाचल हनुमत स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्य भयमुद्राक्ष मालापट्टिकया युतम् पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरेर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे। नारद उवाच। स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः। ब्रह्मोवाच। ब्रह्मन् पुरा विवादो भून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनाः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद् रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः। अर्धमासेन दास्यामि कृतं तु परमं शिवम्। घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः। घटिकादेव काम्यानां कामदाता भवाम्यहम्। शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदम्। घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः। ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे। तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभम्। पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम्। पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाम मन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतम्। तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः। सेवते मण्डलं नित्यं तथा वैयर्धमण्डलम्। वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः। तस्मात् त्वमपि भोपुत्र निवासं घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके। केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति। विधानं तस्य मन्त्रस्य होमं चैव विशेषतः। कियत् कालं तत्र वासं कर्तव्यं तन्मम वद। ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः। द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकम् जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः। निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः। मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा। ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः। तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रेयम् सीतासुतं सूक्ष्मगुणास्वदेहं श्रीरामपादार्पणचेत्तवृत्तिम्। एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च। विधिना विधियुक्तस्तु विधित्वा घटिकाचलं जगाम जयमन्विच्छन् इन्द्रियाणां महामनाः। एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्य भयमुद्राक्ष मालापट्टिकया युतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरेर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे। नारद उवाच। स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः। ब्रह्मोवाच। ब्रह्मन् पुरा विवादो भून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनाः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद् रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः। अर्धमासेन दास्यामि कृतं तु परमं शिवम्। घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमान्नञ्जनासूनु रामभक्तो जितेन्द्रियः। घटिकादेव काम्यानां कामदाता भवाम्यहम्। शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदम्। घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः। ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे। तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभम्। पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे। वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम्। पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतम्। तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः। सेवते मण्डलं नित्यं तथा वैयर्धमण्डलम्। वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः। तस्मात् त्वमपि भूपुत्र निवासं घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके। केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति। विधानं तस्य मन्त्रस्य होमं चैव विशेषतः। कियत् कालं तत्र वासं कर्तव्यं तन्मम वद। ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः। द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकम् जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः। निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः। मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा। ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः। तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रेयम्। सीतासुतं सूक्ष्मगुणास्वदेहं श्रीरामपादार्पणचेत्तवृत्तिम्। एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च। विधिना विधियुक्तस्तु विधित्वा घटिकाचलं जगाम जयमन्विच्छन् इन्द्रियाणां महामनाः। एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्यभयमुद्राक्ष मालापट्टिकयायुतं। पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरेर्ध्यानसंस्थितं। सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे। नारद उवाच। स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः। ब्रह्मोवाच। ब्रह्मन् पुरा विवादो भून् नारायणकपीशयोः। तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनाः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद् रङ्गनायकः। मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः। अर्धमासेन दास्यामि कृतं तु परमं शिवम्। घटिकाचलसंस्थानात् घटिकाचलवल्लभः। हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः। घटिकादेव काम्यानां कामदाता भवाम्यहम्। शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदम्। घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः। ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे। तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभम्। पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे। वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले। तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम्। पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां। नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतम्। तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे। वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः। सेवते मण्डलं नित्यं तथा वैयर्धमण्डलम्। वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः। तस्मात् त्वमपि भूपुत्र निवासं घटिकाचले। कथं वासः प्रकर्तव्यो घटिकाचलमस्तके। केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति। विधानं तस्य मन्त्रस्य होमं चैव विशेषतः। कियत् कालं तत्र वासं कर्तव्यं तन्मम वद। ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः। द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकम्। जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः। निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः। मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा। ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः। तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमाप्रेयम्। सीतासुतं सूक्ष्मगुणास्वदेहं श्रीरामपादार्पणचेत्तवृत्तिम्। एवं ध्यात्वा सदा भक्त्या। तत्पादजलजं मुदा। चतुर्थांशेन होमं वा कर्तव्यं पायसेन च। विधिना विधियुक्तस्तु विधित्वा घटिकाचलम् जगाम जयमन्विच्छन् इन्द्रियाणां महामनाः। एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः।